जय गणेश अगतानां सर्वेषां भक्तमहाजनानां क्षेमस्थैर्यधैर्यवीर्यविजयाभयायोः आरोग्यैश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षैर्वेधा फलपुरुषार्थसिद्ध्यर्थं सकाम्यार्थफलसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं सत्यबुद्धिसमेतवरसिद्धिविनायकस्वामिदेवता निरन्तरकृपाकटाक्षिसिद्ध्यर्थं यथासिद्धे फलपञ्चामृताभिषेकाख्यं कर्म करिष्ये। కింద కూర్చున్న వాళ్ళని ఎవరిని కూడా పైకి పిలవకండి, వాళ్ళందరూ వచ్చేస్తే పైకి మీకు ప్లేస్ ఉండదు. ఓం గంగణపతయే నమో నమః. ధ్యానం గజాననం భూతగణాధిపతిం గవిత్థజంబోబలసారముచ్ఛేదం మాధుతం యోగవినాశకారణం నమామి విఘ్నేశ్వరపాదపంకజం. ఓం గంగణపతయే నమో నమః. అందరూ కూడా మొబైల్స్ తీసేయాలి. మొబైల్స్ తీయకపోతే మా వాళ్ళు వాటిని హ్యాండ్ ఓవర్ చేసుకుంటారు. మొబైల్స్ తీసేయండి. ధ్యాయామి ధ్యానం సమర్పయామి అవాహయామి ఆసనం సమర్పయామి నవరత్నం వాదనార్థం పుష్పాక్షతాం సమర్పయామి పాదయో పాద్యం సమర్పయామి హస్తయోర్ఘ్యం సమర్పయామి ముఖ్యశుద్ధ ఆచమనీయం సమర్పయామి స్నపయామి సిద్ధోదకస్నానం. ఓం మా బోహిష్ఠామయో భవస్థాన ఊర్జయతదసనా మహేరణాయ చక్షసే శివతమోనసస్తస్య భాజయతే హనః మాతరః రంగమామవో యస్య క్షయాయ జన్మధా జనయథా జనః. ఓం భద్రం కన్నేభిః శృణుయామ దేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః శ్రేరంగైస్తవాగుంసస్తనోభిः స్వస్తి న ఇంద్రవృద్ధస్సవాః స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నః సార్క్ష్యో అరిష్టనేమిః స్వస్తి నః బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతిః. ఓం లం నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం కల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం తం వచ్మి సత్యం వచ్మి అవత్వం మాం అవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్యం అవశ్చాత్తాద్ అవపురస్తాత్ ఉత్తరాత్తాద్ అవదక్షిణాత్తాత్ చోద్ధ్వాత్తాద్ అవాధరాత్తాత్ సర్వతో మాం పాహి పాహి సమంతాద్ త్వం వాङ्मयस्त्वं చిన్మయః ఆనందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోసి సర్వం జగదిదం తత్వో జాయతే సర్వం జగదిదం త్వత్తస్థిష్ఠతి సర్వం జగదిదం ద్వయలయమేష్యతి సర్వం జగదిదం ద్వయ ప్రత్యేతి భూమిరాపో నలో నిలో నభః త్వం చత్వారి వాక్పదాని గుణత్రయాతీతః అవస్థాత్రయాతీతః త్వం దేహత్రయాతీతః త్వం కాలత్రయాతీతః త్వం మూలాధారే స్థితోऽసి నిత్యం త్వం శక్తిత్రయాత్మకః త్వాం యోగినో ధ్యాయంతి నిత్యం త్వం బ్రహ్మ త్వం విష్ణుస్త్వం రుద్రస్త్వమింద్రస్త్వమగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ భూర్భువస్సువరో భూర్భముచ్చార్యమన్నాదీం తదనంతరం అనుస్వారః పరతరః ధేందులధితం ఏతత్తవ రుద్ధం ఏతత్తవ మనుస్వరూపం పూర్వరూపం అకారో మధ్యమరూపం స్వారశ్చాంత్యరూపం బిందురుత్తరరూపం తత్వ
सन्धानं संहिता सन्धिः ईशा गणेशी विद्या गणकऋषिः गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि न दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तौ पाशमङ्कुशधारिणौ वरदं हस्ते बिभ्राणं मोषगद्भदं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं गन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दज्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते हस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने तपसुताय श्रीवरदमूर्तये नमो नमः सर्वशिरो योधीते भूयाय कल्पते सर्वविघ्नैर्न बाध्यते सर्वतर्कमेधते पञ्चमहापापात् प्रमुच्यते सायमधेयानोऽधिपतकृतं पापन्नाशयते रातरधीयान रात्रिकृतं पापो नाशयते सायं प्रातः प्रयञ्जानः पापो पापो भवते सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दते सर्वशीर्षमशिष्याय मदेजो यो यदि मोहात् दास्यति समापीयान् भवति स्रावर्तनाद्यञ्जङ्गाममधेते अन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चते वाङ्मे भवति तथ्यामनश्यञ्जपते सविद्यावान् भवति यथर्वणवाक्यम् ब्रह्माद्याचरणं विद्यात् अभिवेदि कदाचनेते योगोर्वान् कुलैर्यजति अवैश्रवणोपमा भवते योगाजैर्यजति ईशोवान् भवते समेधावान् भवति यो मोदकसहस्रेण यजते वाञ्छितफलमवाप्नोति साज्जसमिभिर्यजते स सर्वं लभते च सर्वं लभते तौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमासन्निधौ वाजित्वा सिद्धमन्त्र भवति विघ्ना प्रमुच्यते महादोषात् प्रमुच्यते पापा प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते सर्वविद्भवति स सर्वविद्भवति एवं वेद उपनिषत् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्तुष्टुवागुंसस्तनूभिः क्षेमदेवहितं यदायुः स्वस्ति न इन्द्र वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्च अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमो नमस्ते रुद्रमन्यपवुतो दैटवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः दैडस्यवतमासवं बभूवते धनुः शिवाशरव्यायादवदया न रुद्रवृणया आते रुद्रशिवा तनुरघोरा पापकाशिनी मयानस्तनुभाषन्तमया गिरिशन्ताभिजागशीः रामशङ्गिरिशन्दहस्ते बिभर्षस्तवे शिवाङ्गिरित्रदां कुरु माहि गोसेः पुरुषं
जगतो शिवेन वचसा त्वा गिरिसाच्चा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगो सुमना असतो ध्यवोचदति वक्ता प्रथमो दैव्योऽभिषको अहीवश्च सर्वाञ्जम्भयन् सर्वा आश्च यातु धान्यः सूर्यस्ताम्रो अरुणवुत बभ्रस्स मङ्गलः ये चैमागो रुद्रा अभितो दिक्षुश्रिता सहस्रशो वै शाको हेडयेमहे संव्यावसर्पदनीलग्रेभो विलोहितः नैनं गोपा अदृशन्नदृशन्नदहार्यः तैनं विश्वाभूतानि च दृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्देभ्यो गणन्नमः नमं च धन्वनस्त्वमुभयोर्हार्त्ययोर्ज्या याश्च ते हस्तैजवः परादा भगवो वप अवदत्यधनुस्त्वगो सहस्राक्षसदेषु ते शीर्घजल्गानां मुखाजिवो नः सुमना भव वेद्यं धनुः कपर्दिनो विशल्यो बाणवागुंवतः नेसन्नस्येषव आभुरस्य निषङ्गथे याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः यास्मान् विश्वतस्त्वमयत्मया परिद्भुजा नमस्ते अस्त्वायुधाय न तदाय धृष्णवे उभाभ्यामुदद नमो बाहुभ्यां तव धन्वने हरिते धन्वन हेतिरस्मान् वृणक्तु विश्वतः अथो य यशस्तवाने अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनां पतये नमो नमः बब्लुषाय विव्याधिनेर्नाना पतये नमो नमः हरिकेशाय पवेदिने पुष्टाना पतये नमो नमः भवस्य हेत्यै जगतां पतये नमो नमः रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः भवन्तये वानिवस्कृताय उषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयदेप्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमः निषङ्गिने यशुधिमते तस्कराणां पतये नमो नमः वञ्चदे परिवञ्चदे स्थायूनां पतये नमो नमः निजैरवे परिचराय रण्यानां पतये नमो नमः सृगाविभ्यो जिगागुप्तभ्य पुष्णतां पतये नमो नमः सुमभ्यो नक्तञ्जरभ्य प्रगन्धानां पतये नमो नमः वृष्णेशने गिरिजराय कुलुञ्जानां पतये नमो नमः ऋषिमद्भ्यो धन्वाविद्भ्यश्च वो नमो नमः आतन्वानेभ्यः प्रददधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसर्जभ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो विश्वपतिभ्यश्च वो नमः भवाय धर्मः व्याधिनेभ्य विविध्यन्तेभ्यश्च वो नमो नमः वगणाभ्यस्त्रमोहतेभ्यश्च वो नमो नमः कृत्सेभ्य कृत्सवतेभ्यश्च वो नमो नमः स्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यः रथेभ्यश्च वो नमो नमः
रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः छत्रभ्यः सङ्ग्रहेभ्यश्च वो नमो नमस्तच्छद्भ्यर्थकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यः निषादेभ्यश्च वो नमो नमः इषकृद्भ्यः धन्वकृद्भ्यश्च वो नमो नमः मृगेभ्यः स्वनेभ्यश्च वो नमो नमः स्वभ्यः स्वपदेभ्यश्च वो नमः भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः नीलग्रीवाय च दिगण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरिशाय च शिपिविष्टाय च नमः मेढष्टमाय च सुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्षीयसे च नमः वृद्धाय च संवृध्वने च नमो अग्रयाय च प्रथमाय च नमः आजवेजाजराय च नमः शीघ्रयाय च शेभ्याय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धयाय च नमः सभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः वोर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुचेनाय च सुरथाय च नमः शूराय च वबन्धते च नमः विर्मिणे च पुरोधिने च नमः बिल्मिने च कवचने च नमः श्रुताय च चतुर्धेनाय च नमः दन्दभ्याय च हनन्याय च नमः धृष्णवे च प्रमृषाय च नमः ज्योताय च प्रहिताय च नमः निषङ्गिणे च सुधिमते च नमस्ते स्नेषवे च युधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नेप्याय च नमः सूत्याय च सरस्याय च नमः नाद्याय च वैशन्ताय च कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्मयाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च वटपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीय च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे तमयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च देवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च तरणाय च नमः आचार्याय च लाद्याय च नमः शिष्प्याय च भेण्याय च नमस्य कत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवथ्याय च नमः ककौशलाय च क्षयनाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च कपरेष्ठाय च नमो पदय्याय च निवेश्याय च नमः पागोंसव्याय च रस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः पूर्व्याय च शूर्म्याय च नमः पन्याय च पन्नसत्याय च नमः प्रगुरमाणाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमः वह्किरकेभ्यो देवानागो हृदयेभ्यो नमः विक्षीणकेभ्यो नमः विजन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः प्राभेन्धदत्परे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मभेर्मरुमो येषां किञ्चनाममतो अते रुद्रशिवा तनो शिवा विश्वाः भेजति शिवा रुद्रस्य भेषजे तया न मृडदेवसे नागो रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मदम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् रुद्रातनो मयस्कृतक्ष
क्षयद्वीराय नमसा विधेमते यच्छं जयोश्च मनुरायजे पिता तदस्यामतवरुद्रप्रणीतौ मानमहान्तमुतमानोद्भगं मानौक्षन्तमुतमानौक्षितम् मानवधेः पितरं मोदमादरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोकेतनये मान आयुषमानो घोषमानो स्वेषु रीरिजा वीरान्मानो रुद्रभामितो वधीर्हविष्मन्त नमसा विधेमते गोघ्नवतपोरुषग्ने क्षयद्वीराय सम्नमस्मेते अस्तु रक्षाजनो हि च देव ब्रोह्यधा जनः शर्म यच्छ द्विपरः सदङ्गत्तजदञ्युवानं मृगन्न भेममुपहत्नमुग्रम् प्रणाचरित्रे रुद्रस्तवान अन्यन्ते अस्मन्निभवन्तु सेना रुद्रस्सहेतर्प्रणत्वपरित्वेषश्च धर्मचरघायो नमस्तिरामघवद्भ्यस्तनुष्वमेढ्वस्तोकायतनयाय मृडया ईढष्टमशपतमशुभो नः सुमना भवा परमे वृक्षायुधन्निधाय कृत्यं वसानाचरपिनाकं बिभ्रदागहि विलोयत नमस्ते अस्तु भगवान् यास्ते सहस्रगो हेतयोऽन्यमस्मन्निभवन्तु ताः सहस्राणि सहस्रदा बाहवोस्तव हेतयः यासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रसो ये रुद्रा अधिभूम्या येषागो सहस्रयोजने वधन्वानि तन्मसि अस्मिन्महत्यन्नवेन्दरिक्षे भवाधि नीलग्रीवास्य दिगण्ठाः शर्वाधाक्षमाचराः नीलग्रीवास्यतिगण्ठादिपगो रुद्रा उपश्रिता ये वृक्षेषु शस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विजगादः कवर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथरक्षयैलवृदाय व्युधा ये तीर्थानि प्रचरन्ति सृगावन्दो निषङ्गिणः ये तावन्दश्च भूयागुंसदिशा रुद्राविदस्थिरे येषागो सहस्रयोजने वधन्वानि तन्मसि तन्महत्यन्नवेन्दरिक्षे भवाधि नीलग्रीवास्य दिगण्ठाः शर्वाधाक्षमाचराः नीलग्रीवाच्यतिगण्ठादिवगो रुद्रा उपश्रिता ये वृक्षेषु शस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतया विजगादः कवर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथरक्षयैलवृदाय व्युधा ये तीर्थानि प्रचरन्ति सृगावन्दो निषङ्गिणः ये तावन्दश्च भूयागुंसदिशा रुद्राविदस्थिरे येषागो सहस्रयोजने वधन्वानि तन्मसि रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचेत् दश दक्षिणा दश प्रदेशे असो देशे दशोद्वास्तेभ्यो नमस्ते न मृडयन्ति ते यन्विष्मायश्च न द्वेष्टितं भोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो तारकमिव बन्धनान् मर्त्यान्मक्षय्यमामृतात् यो रुद्रो अग्नौ यो अप्सय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु एते सहस्रमयदं माशामृत्या मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे तवे स्वाहा मृतवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्याय स्वाहा नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ सदा शिवो मग्ना विष्णु सदोषसे मा वर्धन्तु वा अङ्गिरः निम्नैर्वाजेभिरागतौ वायश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसदिश्च मे धीतिश्च मे क्रदश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मवोजश्च मे सहश्च मायुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे ज्ञान च मे
स्थानि च मे परोगुंश च मे शरीराणि च मे ईश्चञ्च माधवत्यञ्च मे मन्यश्च मे भामश्च मे मश्च मे भच्च मे जयमा च मे अयमा च मे वरिमा च मे प्रथमा च मे वश्मा च मे द्राघया च मे वृद्धं च मे वृद्धश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्वशश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुबधं च मे रुद्धं च मे रुद्धश्च मे क्लप्तं च मे क्लुप्तश्च मे मदश्च मे सुमदश्च मे श्रियं च मे मयश्च मे प्रियं च मे नु कामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुधिनं च मे सुवच्च मे सुनृता च मे वयश्च मे रसश्च मे कृतं च मे मथुश्च मे सिद्धिश्च मे सपेतश्च मे कृशश्च मे वृष्टश्च मे जैत्रं च मोद्भद्यं च मे रयश्च मे राजश्च मे पुष्टं च मे पुष्टश्च मे विभुज मे प्रभुज मे बहुच मे भोजश्च मे पूर्णं च मे पूर्णतरं च मे क्षरश्च मे कूजवाच्च मे अन्नं च मे छच्च मे प्रयायश्च मे निवाश्च मे मासाश्च मे तिलाश्च मे गाच्च मे खल्वाश्च मे गोधूमाश्च मे मुषराश्च मे प्रियङ्गवश्च मे नमश्च मे श्यामागाश्च मे निवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपश्च मे श्यामं च मे लोहं च मे निश्च मे आपश्च मे विरुधश्च महोषधयश्च मे कुष्ठवच्यं च मे कृष्णवच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसुज मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्न्यश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सवितारेन्द्रश्च मे सरस्वते च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे शुनश्च मे इन्द्रश्च मे मरुदश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे यवश्च महेन्द्रश्च मे दयश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे गोषुश्च मे रश्मिश्च मे धाभ्यश्च मे धिपतिश्च मौपांसुश्च मे अन्तर्यामश्च मेन्द्रवा यवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धीजमहाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिग्राह्याश्च महेन्द्राग्न्यश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे औष्णश्च मे पात्नेवतश्च मे हारयोजनश्च मे नश्च मे मरिहश्च मे वेदिश्च मे धिष्ठया च मे धश्च मे दुमदाश्च मे ग्रावाणश्च मे सरस्वरपरवाच मे दशमनश्च मे ज्ञानकलशश्च मे वायुव्याश्च मे बोधोश्च माधवनेश्च माग्नेयेद्धञ्च मे अविद्धानं च मे ग्रहाश्च मे सुतश्च मे प्रोढाश्च मे पशदाश्च मवपृथश्च मे मृगागारश्च मे अग्नश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरेरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्ता भृक्च मे सामच मे स्तमश्च मे यजश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे रथं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् आश्च मे विश्वाश्च मे द्रविश्च मे द्रिवी च मे त्यवाच मे विद्योहि च मे विञ्चाविश्च मे विञ्चावे च मे द्रवट्छ मे द्रवट्सा च मे दर्यवाच मे दीर्घोहि च मे विष्ठवाच मे विष्ठवे च उचाच मे अद्वाञ्च मे धैनश्च महाजिर्यज्ञान कल्पतां राण यज्ञान कल्पतां भानो यज्ञान कल्पतां ज्ञानो यज्ञान कल्पतां चक्षुर् यज्ञान कल्पतां श्रोत्रं यज्ञान कल्पतां मनो यज्ञान कल्पतां वाग् यज्ञान कल्पताम् आत्मा यज्ञान कल्पतां यज्ञो यज्ञान कल्पताम् एकादश मे दशश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे
पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च बिजश्च क्रतुश्च शुभश्च मूर्धा च व्यष्टयश्चाञ्जायनश्चाञ्जश्च भुवनश्च भुवनश्चाधिपतिश्च देवोन्मनर्जने बृहत्पदर्थामदान स्वेदेवासोदवादुग्धविमातन्मामायगुंसैर्मथमनश्य मथ जनिष्य मथ वक्ष्यामि मथ वदिष्यामि मथ वदेयं देवेभ्यो आचमद्याचकुंसत्सुषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्तिः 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 तत्र पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदामृतद्वस्ये जाना यदह्नेनातिरोहति एतावानस्य महिमा अदोज्यायागुश्च पुरुषः अदोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि पादोर्ध्वौ दयेत्पुरुषः पादोस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि यज्ञात् सर्वभूताः तस्माद्विराड जायत विराजोऽधिपुरुषः स जातोऽत्यरिच्यत भूमिमुथो पुरः यत्पुरुषेण हविषः देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुध्मः शरद्धवे सप्तास्यासन् परिधयः सप्तसमिधः क्रताः देवायज्ञम् तन्वाणाः दध्नन् पुरुषं वशम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः व्रतं वृषदाज्यम् अशोकस्तागुश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागोऽसि जज्ञिरे तस्मात् तस्मादजायता तस्मादश्वा अजायन्त एके च भयादतः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः व्यकल्पयन् मुखङ्किमस्य गो बाहो ऊरो बाधावुच्छेदे ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैस्यः शूद्र अजायत चन्द्रमा मनसो जातः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च वायुरजायत नाभ्या आसीदन्तरिक्षम् कृष्णाद्यौ समवर्तत पद्भ्यां भवेर्दशस्रोत्रात् सा लोकागो अकल्पयन् वेदाहमेथं पुरुषं महान्तम् प्रत्यवन्नं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनु यदास्ते ध्याता पुरस्ताद्यमुदा जहार
शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः आद्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् दित्यवन्नं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं ह्रीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्य जातः मरुचाय ब्राह्मये प्रजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् स्य देवा असन्वसे स्त्रीश्च ते लक्ष्मीश्च पत्न्यौ होरात्रे पार्श्वे नक्षत्राणि रूपं श्विनौ व्यात्तम् इष्टं मनिषाणा मनिषाणा सर्वं मनिषाणा स्रसीदृशं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम् स्वतः परमान्नित्यं विश्वन्नारायणगौहरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति तदं विश्वस्यात्मेश्वरगो शाश्वतगो शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपदो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ध्याता ध्यानं नारायणः परः जगत्सर्वं दृश्यते श्रूयतेऽपि वा तद्बहिर्जगत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकोशमुद्रेन्दं विश्वशम्भुवम् आत्मकोशप्रदेगाशकं हृदयं चाप्यथोमुखम् अधोनिष्ट्याविदस्यान्तेनाभ्यामुपरि तिष्ठति फालमालाकुलम्बादे विश्वस्यायतनं महत् सन्ततघोषिलाभिस्तुलम्बत्याघोषसन्निभौ अस्यान्ते सुशिरगो सूक्ष्मम् अस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चर्विश्वतोमुखः सोऽग्रभक्तिभजन्निष्टं नाहारमजरः कविः तिर्यगूर्ध्वमधस्यायेरश्मयस्तस्य सन्ततः सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः लीलतो यतमध्यस्थाद्विज्जिल्लेगेव भास्वर नैवारशोकवर्तन्वे पीताभाः स्वात्यनुपमा
शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सेन्द्र सोऽक्षरः परमस्वराट् तगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षौ विश्वरूपाय वै नमो नमः हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः वह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् स्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रेर्मा देवेर्जुषताम् मां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्देन्द्रताम् अर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिह पह्वये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यता त्वां वृणे आदित्यवन्ने तपसाधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वाः तस्य फलानि तपसानुदन्तमायान्तरायाश्च बाह्या लक्ष्मीः पैतुमां देवदगः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे पिबासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यन्नुत मे गृहात् अन्धद्वारां दुराधर्षां नित्यपुष्टां गरीषणीम् ईश्वरी गो सर्वभूतानां तामिह पह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु न सः काममाकूदं वाजः सत्यमशीमहि पशूनां रूपमन्यस्य मयश्री श्रयतां यशः समेन प्रजा भूता मयसम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तस्निग्धानि जिक्लीतवस मे गृहे च देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं वश्चं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेद मावः आवह जातवेद लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रबोधिं गावोदा स्योऽश्वान् विन्देयं पुरुषानहम् न प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व सा पद्मासनस्था विपुलकटितटे पद्मभद्राय दाक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया नीर्दिव्यैर्गजेन्द्रैर्मणिगणगजिते स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिता लोकैकदीपाङ्कुरा मन्मन्दकटाक्षलब्धते भवद्ब्रह्मेन्द्रगङ्गाधराम् त्रैलोक्यकुटुम्बिनीं सरसिजा
वन्दे मुकुन्दप्रिया लक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा अङ्कुशोपाचमभेदमुद्रां करैर्वहन्ते कमलादनस्थाम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्थे ते देव्यदितेऽग्निमन्नादमन्ना ध्यायादधे आयङ्गौः पृष्णरक्रमे दिशदन्मातरं पुनः इतरं च प्रयन् सुवः श्रद्धामि विराजति वाक्पतङ्गाय शुश्रिये प्रत्यस्य वहद्युभिः स्य प्राणादपानत्यन्तश्चरति रोचना व्याख्यन्महिषः सुवः ग्रद्धः परो वपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वद्धीपयामसि ते मन्यपराप्तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः देवी हिरण्यगर्भिणी देवी प्रसूपरी सदने सत्यायने सीता द्रवती सावित्री अनो देवी मह्यङ्गी महीधरणे महत्यधिष्ठा शृङ्गे यज्ञे यज्ञविभीषणे इन्द्रपत्ने व्यापिने सरसिज इह युमते जलशयने श्रियन्धा राजा भृत्यन्धो परिमेदिने स्वपरिदत्तङ्गाया पत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखें देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधराः प्रचोदयात् रण्यपात्रं मधोः पूर्णं दधाति मधव्यसानेति यथा ब्रह्मणमुपहरति एकदैव यजमानायुष्टे च दधाति पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ते प्रचोदयात् प्रसिद्धिविनायकस्वामिने नमो नमः अमृताभिषेकोऽस्तु पंचामृताभिषेको अस्तु जय बोलो गणेश महाराज की जय Aku